ॐ श्री गणेशाय नमः। अथ श्री गणेशमंगलाष्टकम्। गजाननाय गांगेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मंगलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मंगलम्। इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मंगलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मंगलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्ध तारणायास्तु मंगलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मंगलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मंगलम्। मंगलं गणनाथाय मंगलं हरशूननये मंगलं विघ्नराजाय विघ्नहर्तेस्तु मंगलम्। श्लोकाष्टमिदं पुण्यं मंगलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्री गणेशाय नमः। गजाननाय गांगेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मंगलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मंगलम्। इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मंगलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मंगलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्ध तारणायास्तु मंगलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मंगलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मंगलम्। मंगलं गणनाथाय मंगलं हरशूननये मंगलं विघ्नराजाय विघ्नहर्तेस्तु मंगलम्। श्लोकाष्टमिदं पुण्यं मंगलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्री गणेशाय नमः। गजाननाय गांगेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मंगलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मंगलम्। इभवक्त्राय चेन्द्रादि
वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च
विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन
सर्वविघ्ननिवृत्तये श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय
नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्
प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम्। श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः।
गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्थ तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो
क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्ध तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्ध तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये श्रीगणेशाय नमः। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नद्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानर्ध तारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे
प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरशूननये मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। श्रीगणेशाय नमः।